संपत्क्षेत्रस्य कारणीकर्तृः प्रातः स्मरणीय अस्माकं नृपाय नमो नमः। दीर्घदण्डनमस्कारः। आं सर्वे स्वस्थं वा? खादतु खादतु पिबतु पिबतु। अस्तु अस्तु समाप्तं समाप्तं। बालाः, इयं सन्तोषस्य पूर्वे एका कथा अस्ति। आम्, पुरातनकाले मम पूर्वजाः पितामहः स्वपूर्वजानां कथां कथयति। ते कथं कष्टम् अनुभवन्ति, दुःखकूपात् कथम् आगच्छन्ति इति संक्षिप्तकथां बालाः शृण्वन्ति। वयमपि शृण्मः। असाध्यम् असाध्यम् किं कुर्मः? किम् असाध्यं? न असाध्यं, सर्वं साध्यमेव। यथा हि एकेन चक्रेण नरकस्य गतिर्भवेत्, एवं पुरुषकारेण विना दैवं न सिद्ध्यति। अधुना वयं दुरावृत्त्यस्तस्य प्रयत्नः तथा तत् फलमपि पश्यामः। जयतु महाराज, अहं प्रणमामि। आगमनस्य कारणं किम्? महाराज, ग्रामजनानां जीवनम् अति कष्टं। क्षेत्रे जलमपि नास्ति। एवं वा? कावेरी नद्यां जलं वहति खलु? महाराज, जलम् अस्ति एव, परन्तु तेभ्यः प्रयोजनं नास्ति। अस्तु, अहं परिहरिष्यामि। धन्यवादः महाराज, अहं निर्गच्छामि। नूनमेव ग्रामीणानां सहायं करिष्यामि। इदमेव मम दृढनिर्णयम् अस्ति। आम्, मार्गम् अस्ति एव, परन्तु आङ्ग्लानाम् अनुमतिं प्राप्तव्यम्। तत्र गत्वा अनुमतिं प्राप्य अत्र आगमिष्यामि। आङ्ग्लानाम् अनुमतिं प्राप्तवान्, परन्तु पुनः समस्या आसीत्। समस्या परिहारः कथं करिष्यन्ति इति पश्यामः। वत्स, त्वं किमर्थं दुःखिता असि? पूज्य जननी, अहं नमामि। जननी, वयम् एका समस्याभुगे स्मः। कावेरी नदी जलबन्धनस्य आर्थिकसमस्या अस्ति। न जानामि कथं परिहरिष्यामि। आर्थिकसमस्या तु गम्भीरा एव। अस्तु, अहं परिहरिष्यामि। अत्र आगच्छतु। अस्मिन् करण्डके रजतं, तत्र सुवर्णम्, अत्र वज्रमस्ति। सदुपयोगं कुरु। अहं धन्योऽस्मि। वत्स, संस्थानस्य मेधावी जनान् आह्वयतु। शुभस्य शीघ्रं कार्यं प्रारम्भं कुर्मः। पूज्य जननी, धन्यवादः।
राज्ञः तथा मेधावीजनानां सूचनानुसारेण कृतं महत् कार्यं पश्यामः। स्वामी, वयमपि साहाय्यं कुर्मः, सर्वे आगच्छन्तु। इदं मम योजनम् अस्ति। अत्रैव जलबन्धनस्य कार्यारम्भं कुर्मः। शिलायाः मध्यभागे चूर्णस्य लेपनम् अतिमुख्यं, तदा एव दुराभवति। इदं मम योजनम्। अत्र उद्याननिर्माणम् अति आवश्यकम्। अत्र पुष्पवाटिका, तत्र बृहत् वृक्षाः। इदमेव मम योजनम्। बालाः, कथा कथमासीत्? ज्ञानदायिका आसीत्। अस्माकं राज्ञः विकासकार्याणि बहु सन्ति। अधुना केवलम् एकं बृहत् कार्यं पश्यतु।